नमस्कारः प्रियदर्शकाः। यथा सज्जनाः मणिनूपुराणां सुकोमलध्वनिरिव चेतः प्रसादकैः वचोभिः समेषां मनांसि मोहयन्ति, तथैव अस्मदीया वृत्तविलसिता वार्तावली अपि नित्यनूतनप्रमाणैः भवतां संस्कृतानुरागिणां मनांसि मोदयितुं प्रयतते। नूतनं चैकमङ्कम् आदाय उपस्थिताः वयं सति सञ्जयोऽहम्। अहं चास्मि ऋचा। मयापि अभिनन्द्यन्ते सर्वे दर्शकाः। सञ्जयस्य वचनानुसारम् अद्यतनोऽपि अङ्कः वैविध्यविलसितः समानीतोऽस्ति। संस्कृतचलच्चित्राणां च निर्मातुः उपस्थितिः अद्य प्रमुखं वैशिष्ट्यं। मन्ये स तु सूत्रधारः संस्कृतेन चलच्चित्रविधायाः। सूत्रधारस्य उपस्थितिः कोऽस्ति सः, कुत्र चास्ति? विरम तावत् किञ्चित् सन्तोषं धारय। जानासि, ज्ञानं लभ्यं प्रयत्नतः। अर्थेन भेषजं लभ्यम् आरोग्यं न कदाचन। अर्थेन ग्रन्थसंभारः ज्ञानं लभ्यं प्रयत्नतः। धन से दवा खरीदी जा सकती है, स्वास्थ्य नहीं। इसी प्रकार धन से बड़े बड़े ग्रंथ लिए जा सकते हैं, परंतु ज्ञान तो प्रयत्न और परिश्रम करने से ही प्राप्त किया जा सकता है। Money can fetch you medicine, not health. Similarly, through money you can buy voluminous books, but knowledge can be acquired only through sustained efforts and hard work. ऋचे, वार्ता जगति अपि ज्ञानलाभाय निरन्तरं प्रयासाः प्रवर्तन्ते, तदा चैव आविर्भवति वार्तानां प्रवाहिधारा। जम्मूकश्मीरस्य उरी क्षेत्रे आतङ्कवादिभिः सैन्यकार्यालये विहिताक्रमणे सैन्यबलैः 4 आतङ्कवादिनः व्यापादिताः। अस्मिन् सङ्घर्षे 17 सैनिकाः वीरतां गताः। सैन्यबलैरुदीरितं यत् पाकिस्तानस्य एतादृग्घृणितकार्यं यथोचितं प्रत्युत्तरयिष्यति। अमेरिकायाः टेट्पो दाना रोहराबाचर इति संसदाभ्यां पाकिस्तानम् आतङ्कवादिदेशत्वेन घोषयितुम् अमेरिकीयसंसदि विधेयकं प्रस्तुतम्। टेट्पो प्रावोचत् यत् पाकिस्तानस्य दायित्वबोधशून्यो व्यवहारः प्रतिवेशि राष्ट्राणां कृते गभीरचिन्ताविषयोऽस्ति। केन्द्रीय मन्त्रिमण्डलेन आगामि वर्षादारभ्य रेलविभागीय अर्थसङ्कल्पस्य सामान्यार्थसङ्कल्पपत्रे विलयनाय निर्णीतम्। वित्तमन्त्री अरुण जेटली अवादीत् यत् प्रशासनस्य अनेन निर्णयेन रेलमन्त्रालयस्य वित्तीय स्वतन्त्रता न कथमपि दुष्प्रभविष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना एकस्मिन् उच्चस्तरीयोपवेशने द्वीपानां सम्पूर्णविकासः समीक्षितः। भारतं 200-1300 द्वीपान् अधिकुरुते। एषु च 26 द्वीपाः अधिकारिभिः सर्वाङ्गीणविकासाय प्राथम्येन प्रस्ताविताः। अरुणाचलप्रदेशे मुख्यमन्त्रिणं प्रेमा खाण्डुवर्यं समेत्य 43 विधायकाः कांग्रेसदलं परित्यज्य पीपल्स पार्टी ऑफ अरुणाचल प्रदेश दलं समाविष्टाः। अवधेयमिदं यदचिरमेव सर्वोच्चन्यायालयस्य निर्देशानन्तरं राज्ये कांग्रेसदलेन प्रशासनं विरचितमासीत्। भारत फ्रांस देशाभ्यां राफेल युद्धविमानक्रयण सन्धिः हस्ताक्षरी प्रमाणितः। भारतयात्रारतेन फ्रांसस्य रक्षामन्त्रिणा ज्यां-यीव ली ड्रियॉन वर्येण भारतीय रक्षामन्त्रिणा मनोहर पर्रिकरेण च सम्बन्धितपत्रेषु हस्ताक्षराणि विहितानि। केन्द्रीय मानव संसाधन विकास मंत्री प्रकाश जावडेकरः गौहाटीस्थे भारतीय प्रौद्योगिकी संस्थाने परम ईशान नामकस्य महासङ्गणकस्य शुभारम्भं व्यदधात्। अनेन साकं गुवाहाटीस्थेन भारतीय प्रौद्योगिकी संस्थानेन औपचारिकरूपेण परम ईशान सङ्गणकव्यवस्था समधिगता। भारतेन ओडिशा तटक्षेत्रे भूमितो नभसि प्रहारक्षमतान्वितं बराक 8 प्रक्षेपास्त्रं साफल्येन परीक्षितम्। भारत इस्राएल देशाभ्यां संयुक्तरूपेण विकासितं सुदूरान्तराल प्रहारक्षमम् इदं प्रक्षेपास्त्रं चान्दीपुरे एकीकृत परीक्षणकेन्द्रात् चलप्रोद्दीपनतन्त्रमाध्यमेन सफलतया परीक्षितम्। रूसे सम्पन्नेषु संसदीय निर्वाचनेषु राष्ट्रपतेः व्लादिमीर पुतिनस्य दलेन विजयः अधिगतः। निर्वाचनेषु शासनाधिरूढेन यूनाइटेड रशिया दलेन सर्वाधिक बहुमतम् अवाप्तम्। संजय,
जनसामान्यानां प्रचलितभाषामेव प्रवाही वार्तासु संस्कृतभाषायाः अपि धारा अनिरुद्धा अप्रतिहतगतिका एव लक्षिता। नूनम् इयमपि सम्प्रति लोकप्रिया एव लक्ष्यते भाषा। आम्, संस्कृतेन तु सम्प्रति चलचित्राण्यपि निर्मीयन्ते। दर्शकाः अचिरमेव इष्टिः नामकं संस्कृतचलचित्रमेकं प्रदर्शितं। तस्यैव निर्माता निर्देशकश्च डॉक्टर जी प्रभः अद्य अस्मदीयो विशिष्टातिथिः। संजय, उत्कण्ठा मे वर्धते तराम् अलं पूर्वपीठिकया। चेन्नईस्थ लोयला महाविद्यालयस्य ओरियेण्टल् लैङ्ग्वेजेस् विभागस्य पूर्वाध्यक्षः वर्तते जी प्रभ महोदयः। एषः संस्कृतचलच्चित्रनिर्मातृरूपेणापि प्रसिद्धः। अग्नये अपि च अक्कितम नामनी चलच्चित्रे निर्माय प्रप्रथमवारं सामाजिकसन्देशयुतम् इष्टिः इति संस्कृतचलच्चित्रं निर्मितम्। इदं चलच्चित्रं स्त्रीशिक्षायाः महत्त्वं ख्यापयति। भवता दृष्टं किं? मया लिखितम् एतत् पठ्यताम्। अहो कष्टं, पठितुं न जानाति वा? तर्हि कितं मन्त्रः श्लोकः वा भवता उद्गीरन्ते? अहो महापण्डितः, किन्तु पठितुं अशक्तः, लेखितुं न जानाति एव। बहुविवाहादि सामाजिक कुप्रथाः विरुध्यापि प्रबोधयति। पुरातनपरम्पराभिः सह आधुनिकतायाः सम्यक् सामञ्जस्यकरः असौ अद्यास्ति अस्मदीयः संवादातिथिः। अस्माकं यागक्रियायाः अध्ययनार्थम् अत्र आगता एषा। ओ प्राचार्य किम्? तस्याः संस्कृतज्ञानम् अस्ति किम्? संस्कृतं? यस् यस्, संस्कृत। जी प्रभा महोदय, स्वागतं। वार्तावलीपक्षतः अहं भवतः अभिनन्दनं करोमि। सर्वप्रथमम् अहं ज्ञातुम् इच्छामि यत् संस्कृतभाषायां संस्कृतचलच्चित्रनिर्माणे भवतः कः हेतुः इति। अहं मलयाळभाषायां ग्रन्थकारः अस्मि। एवं संस्कृतम् अपि अपठन्, संस्कृतभाषा अध्यापकः अस्मि। तस्मात् कारणात् संस्कृतभाषायामपि प्रचुर प्रेमम् अस्मि। तत्कारणात् अहं संस्कृतभाषायां सामाजिकविषये इतः परं न चलच्चित्रम् अस्ति। बिकास् आफ् देट् ऐ टुक् that Sanskrit movie in a social way. अस्तु महोदय, यत् इष्टि चलच्चित्रमस्ति तस्य वैशिष्ट्यं किमस्ति? इष्टि इति पदस्य अर्थः यागः इति अथवा आत्मान्वेषणम् इति। एवं केरळराज्ये नम्बूदिरिसमुदायः अस्ति। इदानीमपि तत्र नम्बूदिरिसमुदायः प्रबलः अस्ति। तत् समुदाये एतावत् अनाचारः आसीत् पूर्वतः। इदानीं न। तत् अनाचारः एतत् चलच्चित्रेण अहं प्रदर्शयितुं श्रमं करोमि। एवं केरले तथैव च दक्षिणीयप्रदेशेषु संस्कृतपरम्परा दृढमूला अस्ति। नेडुमुडि वेणु, मोहनलाल, मञ्जु वारियर् समाः अभिनवप्रवीणाः अपि संस्कृतनाट्यक्षेत्रे रुचिमन्तः। तत्र किं वर्तते कारणं? केरळदेशे कावालं नारायणपडिक्कर् इति नाट्याचार्यः आसीत्। He has given much more importance for Sanskrit dramas, especially Kalidasa's and Bhasa's drama. He brought out so many cinema actors into the stage and he enacted such dramas in the stage.
तत्कारणात् संस्कृतनाटकानाम् आभिमुख्यम् अत्र अस्ति। साधारणजनानाम् अपि संस्कृतनाटक आस्वादनम् अत्यधिकम् अस्ति प्रत्येकतया इन् केरळदेशे। That is also giving some inspiration for taking Sanskrit movies from that side. एतावता संस्कृतक्षेत्रे 4 चलच्चित्राणि सन्ति, किन्तु तानि चलच्चित्राणि आध्यात्मिकविषय अथवा आत्मकथाविषयम् एव। किन्तु एतत् चलच्चित्रम् इष्टि सामाजिकविषयं प्रस्तौति। प्रथमवारमपि च सामाजिकदृष्टिं प्रस्तौति। प्रथमचलच्चित्रः सामाजिकविषयं प्रस्तौति। इष्टि इति चलच्चित्रस्य कथावस्तु सामाजिकविषयम् एव। 20तमशतकस्य मध्यकाले प्रवर्तं कथा एषा। भवान् जानाति किल, तत्र केरळदेशे वी.टी. भट्टतिरिप्पाड् इति महोदयः नवोत्थान नम्बूदिरिसमुदाये नवोत्थान प्रवर्तनम् अकरोत्। एवं तत् समुदाय परिवर्तनयत्नं प्रचोदयति एतत् विषयः। इष्टि इति चलच्चित्रविषयः। वी.टी. भट्टतिरिप्पाड् he is a very great reformer in Nambudiri community, and from his activity I got the inspiration for this film Ishti. शोभनम्, अतिशोभनम्। अस्माभिः सह संवादार्थम् अहं बहुशः धन्यवादान् ज्ञापयामि। नमस्कारः। नूनं संस्कृतभाषा सर्वदैव नीतिसम्पोषिका, समाजे च दृढमूल कुप्रथानां निवारणकरी। नैके च संस्कृतविद्वांसः एनाम् अवलम्ब्य समाजप्रबोधने रताः। संजय, मा विस्मर, संस्कृते प्रबोधनं शिक्षणेषु संस्कृतम्। नमस्कारः। वार्तावल्याः संस्कृतशिक्षणकक्षायां भवतीनां च अद्य पुनः स्वागतम्। आदौ पुनरभ्यासः। मम हस्ते कन्दुकं। मम हस्ते कस्मिन् कन्दुकं? मम हस्ते चषकः। कस्मिन् चषकः? चषके जलं। कस्मिन् जलं? भवती अत्र आगच्छतु। भवती अत्र आगच्छतु। भवती अत्र आगच्छतु। छात्राः, एताः छात्राः, छात्राणां हस्तेषु कन्दुकानि। छात्राणां हस्ते एषा मालायां पुष्पाणि। मालायां एताः मालाः। एताः मालासु पुष्पाणि। कासु पुष्पाणि? पुष्पेषु सुगन्धः। पुष्पेषु पुष्पे सुगन्धः। पुष्पेषु सुगन्धः। बहु शोभनं, समीचीनं। कन्दुके हरितः वर्णः। कन्दुके कन्दुकेषु हरितः वर्णः। केषु हरितः वर्णः? वार्तापत्रं। वार्तापत्रे वार्ताः समाचारः इति हिंदी भाषायां। वार्तापत्रे वार्ता। वार्तापत्रेषु वार्ताः। वार्तापत्रेषु बहु शोभनं। वृक्षे वृक्षे वृक्षेषु। वृक्षे वृक्षे काकः। वृक्षे वृक्षेषु बहु शोभनम्। अक्टोबर् मासस्य 2 दिनाङ्के गांधी महोदयस्य जन्मदिवसः। कस्मिन् दिनाङ्के? द्वितीये दिनाङ्के। 5-6-7 दिनाङ्केषु परीक्षा। 5-6-7 दिनाङ्केषु परीक्षा। अस्माकं परीक्षा कति दिनाङ्केषु? 5-6-7 दिनाङ्केषु परीक्षा। सर्वेषु दिनेषु सूर्य उदेति। सर्वेषु दिनेषु सूर्यः कदा उदेति? सर्वेषु दिनेषु। भवत्सु, भवति, भवत्सु। भवत्सु एषः सूर्यप्रकाशः।
भवत्सु एषा सूर्यप्रकाशः। केषु सूर्यप्रकाशः? भवत्सु। अस्मासु एषा सूर्यप्रकाशः। अत्र आगच्छतु। अस्मासु एषा सूर्यप्रकाशः। केषु एषा सूर्यप्रकाशः? बहु सम्यक्, समीचीनं। पूजा, पूजा अत्र आगच्छतु। एषा पूजा, एषा पूजा। भवत्यां भवतीषु, भवतीषु एषा पूजा। कासु एषा पूजा? भवतीषु एषा पूजा। अस्मासु एषा पूजा। कासु एषा पूजा? अस्मासु एषा पूजा। बहु शोभनं, गच्छतु। वार्तावलीषु वार्ताः। कासु वार्ताः? समाचारपत्रेषु वार्ताः। वार्तायां वार्ता। वार्तासु लतासु, लतासु पत्राणि। लतासु कानि? लतासु माता। मातृषु स्नेह। मातृषु कासु स्नेह? अधुना एकं गीतं। वाटिकासु वृक्षा, वृक्षेषु शाखा, शाखासु चट्टिका, कूजन्ति चींची, पर्वतेषु निर्झरा, निर्झरेषु नद्यः, नदीषु धाराः, प्रवहन्ति सींसी, काननेषु कुञ्जाः, कुञ्जेषु वल्यः, वल्लीषु कोकिलाः, कूजन्ति कूकू, शालासु भित्तयः, भित्तिषु प्रस्तराः, प्रस्तरेषु वानराः, कुर्वन्ति खूखू। सम्पन्ना इयं कक्षा। आगामि सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। विभक्तिषु सप्तमी, सप्तम्यां सुगमशिक्षणम्। सप्तमी सप्तमी। संस्कृतिषु नैतिकता, नीतिषु आनन्दः, वार्तावलीषु मोदः। ऋचे, सप्तमी चिन्तने विलुप्ता किम्? नहीं नहीं, अत्रैवास्मि शब्दमाधुर्येषु मग्ना। कथय, अङ्कस्य उपप्रभागेषु अधुना किम्? नहि त्वं माम् अपि जानासि, कस्यचिदपि पाषाणस्य मनोरममूर्तित्वेन परिणमनं नूनं शिल्पिनः एव कौशल्यम्। एवमेव भारतीयचलच्चित्रजगत्यपि ये केऽपि जनाः अपरिष्कृतपाषाणरूपाः आसन्, तेषाम् अभिनयपटु कलाकारित्वेन प्रतिष्ठापनं नूनं शिल्पिविशेषस्यैव कृतित्वमस्ति। अयं च शिल्पी सुविख्यातो अस्ति यशः चोपड़ा इति नाम्ना। न जाने मेरे दिल को क्या हो गया। प्रेम भावः प्रणय भावः ननु अयं वयसः कस्मिन्नपि दशायाम् आविर्भवेत् एतावान् आनन्दप्रदः यदयं नूनम् अनुभूतिविषयः एव। एनामेव प्रणयानुभूतिं साकारतां मूर्तरूपताम् आपाद्य चित्रपटे प्रस्तुता प्रणयाधिराजेन निर्मातृनिर्देशकेन यशचोपड़ा वर्येण। यशः चोपड़ा सः नाम चलचित्रकारः येन हि न कदापि कथञ्चिदपि प्रणयभावः जरत्वमापादितः। ऐ मेरी ज़ोहरा जबीं तुझे मालूम नहीं, तू अभी तक है हंसी और मैं जवान, तुझ पे कुर्बान मेरी जान मेरी जान। प्रणयाराधनस्य प्रत्येकमपि अङ्गोपाङ्गं चित्रपटे प्रकाशयन् असौ प्रकीर्तितः प्रणयाधिराजः, किंग ऑफ रोमांस। मेरे दिल में आज क्या है
तू कहे तो मैं बता दूं। धूल का फूल इति चलचित्रद्वारा निर्देशकत्वेन वृत्तिमारभमाणः यशः चोपड़ा वक्त चलचित्रात् प्रभृति बहुकलाकारान्वितानां चलचित्राणां युगम् आरब्धवान्। चिनाय सेठ, जिनके अपने घर शीशे के हों वो दूसरों पर पत्थर नहीं फेंका करते। निर्मातृनिर्देशकस्य यश चोपड़ा वर्यस्य चलचित्रैः सममेव मुम्बै चलचित्रजगतः नैकेषां नितान्तसफलाभिनेतॄणाम् अभिनयजीवनमपि भूरिशः अभ्युदयमापन्नम्। आज मेरे पास बिल्डिंगें हैं, प्रॉपर्टी है, बैंक बैलेंस है, बंगला है, गाड़ी है, क्या है तुम्हारे पास? मेरे पास माँ है। संगीतमस्तु उत वा शक्तिप्रदर्शनम् अथवा संवादलेखनं वा, अस्य तु सकलविधमेव कर्तृत्वं चलचित्रानुरागिभ्यः प्रियतममासीत्। चलचित्रसम्बन्धिनी कल्पकता, नित्यनूतनप्रयोगाणां विषये अभिरुचिश्च नूनं निरन्तरं यशसः यशोभिवर्धिनी एव सेत्स्यति। एक दूसरे से यही कहते रहे, कभी मैं कहूं नहि मदिरा न चैव धूम्रपानं यशसे कदापि प्रियतमासीत्। तदीयं तु केवलम् एकमेव व्यसनमासीत्, चलचित्रं चलचित्रम्। साम्प्रतं नैषः यशः चोपड़ा अस्मत् सान्निध्ये, परं तदीयचलचित्राणि यशराज फिल्म्स् चेति संस्था च आसां मनोरमप्रणयकथानां चिरन्तनाख्यानकारिणी सन्ति। भारतीय चलचित्र जगत् नूनमेव ऋणानुबद्धमस्ति ईदृशां तपोमय जीवनयापकानां। ऋणानुबद्धा? पितृऋणमपि श्रेष्ठमेकं ऋणं वर्तते। निःशेषं च भारतमपि अस्मदीय राष्ट्रपितुः महात्मा गान्धिनः ऋणेन उपकृतम् एव अस्ति। दिव्यचरितः एषः महापुरुषः अस्मदीये सद्यस्तने स्पर्धागीतेऽपि विषयीभूतोऽस्ति। दर्शकाः अपि स्मर्यते न वा स्पर्धागीतमिदं? दे दी हमें आजादी बिना खड़ग बिना ढाल, साबरमती के संत तूने कर दिया कमाल। दे दी हमें आजादी बिना खड़ग बिना ढाल, साबरमती के संत तूने कर दिया कमाल। आंधी में भी जलती रही गांधी तेरी मशाल, साबरमती के संत तूने कर दिया कमाल। दे दी हमें आजादी बिना खड़ग बिना ढाल, साबरमती के संत तूने कर दिया कमाल। रघुपति राघव राजा राम। अयि भो संस्कृतसेविनः, एतत्कृते देशभक्तिपरिप्लावितान् स्वीयगीतानुवादान् यथाशीघ्रमेव प्रेषयन्तु भवन्तः। प्रतीक्षामहे वयम्। तदर्थं च अन्तिमावधिरस्ति सेप्टेम्बर् मासीयः 26 दिवसः। निर्णयघोषणं च अक्टोबर् मासे प्रथमे दिने भविष्यति। ऋचे अस्मदीय दर्शकानां स्नेहसिक्तपत्राणां ऋणेन अपि अभिभूताः वयम्। ऑस्ट्रेलियातः हिमांशु पोटा लिखति, कार्यक्रमेषु रञ्जन वर्यस्य साक्षात्कारं तु अतीव ज्ञानवर्धकं मनोहरं चासीत्। रञ्जन वर्यस्य मधुरस्वरं संस्कृतभाषणं च आनन्ददायकम् आसीत्। अर्धहोरावधिः कुत्र गच्छति इति न जाने। प्रियदर्शकाः, स्नेहमयः ऋणतन्तुरेषः आयत्यामपि अविच्छिन्नो वर्तेत। अस्मदीयः आगामी अङ्कः आदिशक्तेः भगवत्याः नवरात्रोत्सवपूर्वकम् अस्माकं राष्ट्रपितुश्च स्मरणपूर्वकं वैशिष्ट्यान्वितो वर्तिष्यते। तस्योपकल्पनार्थं सम्प्रति अनुज्ञापयन्तु अस्मान्। नमो नमः।
गगने नवशशिबिम्बं विकिरति विरलमयूखम् गायति हृदयोल्लोलतरङ्गित वारिधिस्तरलमपूर्वः जाने न कथं भुवनं सकलं जायेत मधुरमयम्